विद्युद्दामसम प्रभामृगपते स्कंधस्थितां भीषणां कन्याभिः करवालकेट विलस वस्ताभिरासेवितां हस्तैश्चक्रगदासिखेट विशिखा चापं गुणं तर्जनिं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। अथ द्वादशोऽध्यायः देव्युवाच एभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्य संशयम् मधुकैटभनाशं च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वत् वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टावियोजनम् शत्रुभ्यो न भयं तस्य दस्युतो वा नराजतः न शस्त्रा न लतो यौघात् कदाचित् सम्भविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्यनयनं महत् उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यं शमयेन्मम यत्रेतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्धिमोक्ष्यामि सान्निध्यं तत्र मे स्थिति बलिप्रदाने पूजाया मग्निकार्ये महोत्सवे सर्वं ममेतन्माहात्म्य मुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिशिक्ष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तया चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति
कल्याणं चोपपद्यते नन्दते च कुलं पुंसं माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणा दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् संघातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानां शेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेव नाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घधूपैश्च गन्धदीपैस्ततोत्थमैः विप्राणां भोजनैहोमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धैषु चरितं यन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृतः ब्रह्मणा च कृतस्तास्तु प्रयच्छन्ति शुभं मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा कुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा तेन स्थितः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तर्धीयत तेऽपि देवा निरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्नि महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः
संभूय कुरुते भूप जगतः परिपालनम् तयैतन्मोह्यते विश्वम् सैव विश्वम् प्रसूयते सायाचिता च विज्ञानम् तुष्टा रुद्धिम् प्रयच्छति व्याप्तम् तयैतत् सकलम् ब्रह्मांडम् मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धि प्रदा गृहे सेवा भावे तथा लक्ष्मी विनाशायोपजायते स्तुता संपूजिता पुष्पै धूपगंधादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे तथा शुभां श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देव्याश्चरित महात्म्ये सत्या सन्तु श्रीजगदम्बार्पणमस्तु।